नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणं किष्किन्धाकाण्डं द्वितीयः सर्गः। सुग्रीवमन्त्रः। तौ तु दृष्ट्वा महात्मानौ भ्रातरौ रामलक्ष्मणौ वरायुधधरौ वीरौ सुग्रीवः शङ्कितोऽभवत्। उद्विग्नहृदयः सर्वाः दिशः समवलोकयन् न व्यतिष्ठत कस्मिंश्चित् देशे वानरपुङ्गवः। नैव चक्रे मनस्ताने वीक्षमाणो महाबलौ कपे परमभीतस्य चित्तं व्यवससादः। चिन्तयित्वा स धर्मात्मा विमृश्य गुरुलाघवं सुग्रीवः परमोद्विग्नः सर्वैरनुचरैः सह। ततः सशिवेभ्यस्तु सुग्रीवः प्लवगाधिपः शशंस परमोद्विग्नः पश्यंस्तौ रामलक्ष्मणौ एतौ वनमिदं दुर्गं वालिप्रणिहितौ ध्रुवं छद्मना चीरवसनौ प्रचरन्ता विहागतौ। ततः सुग्रीवसचिवाः दृष्ट्वा परमतन्विनौ जग्मुर्गिरितटात् तस्मात् अन्यच्छिखरमुत्तमम्। ते क्षिप्रम् अधिगम्यात यूतपायूतपर्षभं हरयो वानरश्रेष्ठं परिवार्योपतस्थिरे। एकमेकायन गताः प्लवमाना गिरेर्गिरिं प्रकम्पयन्तो वेगेन गिरीणां शिखराण्यपि। ततः शाखामृगा सर्वे प्लवमाना महाबलाः बभञ्जुश्च नकांस्तत्र पुष्पितान् दुर्गसंश्रितान्। आप्लवन्तो हरिवराः सर्वतस्तं महागिरिं मृगमार्जारशार्दूलान् स्त्रासयन्तो ययुस्तदा। ततः सुग्रीवसशिवाः पर्वतेन्द्रं समाश्रिताः सङ्गम्य कपिमुख्येन सर्वे प्राञ्जलयस्थिताः। ततस्तं भयसंविघ्नं वालिकिल्बिषशङ्कितम् उवाच हनुमान् वाक्यं सुग्रीवं वाक्यकोविदः। सम्प्रमस्त्यज्यतामेषः सर्वैर्वालिकृते महान् मलयोऽयं गिरिवरः भयं नेहास्ति वालिनः। यस्मादुद्विग्नचेतास्त्वं प्रधृतो हरिपुङ्गव तं क्रूरदर्शनं क्रूरं नेह पश्यामि वालिनं। यस्मात्तव भयं सौम्य पूर्वजात् पापकर्मणः सनेकवाली दुष्टात्मा न ते पश्याम्यहं भयम्। अहो शाखामृगत्वं ते व्यक्तमेव प्लवङ्गम लघुचित्ततयात्मानं न स्थापयसि यो मतौ बुद्धिविज्ञानसम्पन्नम्। इंकितैः सर्वमाचर न ह्यबुद्धिं गतो राजा सर्वभूतानि शास्तिः। सुग्रीवस्तु शुभं वाक्यं श्रुत्वा सर्वं हनूमतः। ततः शुभतरं वाक्यं हनूमन्तमुवाचः। दीर्घबाहु विशालाक्षं शरचापासिधारिणौ कस्य न स्याद्भयं दृष्ट्वा हेतौ सुरसुतोपमं। वालिप्रणिहितावेतौ शङ्केऽहं पुरुषोत्तमौ राजानो बहुमित्राच्च विश्वासो नात्र हि क्षमः। अरयश्च मनुष्येण विज्ञेयाच्चन्नचारिणः विश्वस्तानामविश्वस्ताः रन्ध्रेषु प्रहरन्ति कृत्येषु वालिमेधावी राजानो बहुदर्शनाः भवन्ति परहन्तारः। ते ज्ञेया प्राकृतैर्नरैः तौ त्वया प्राकृतेनेव गद्वा ज्ञेयौ प्लवङ्गम। इंगितानां प्रकारैश्च रूपव्याभाषणेन च लक्षयस्व तयोर्भावं प्रहृष्टमनसौ यदि। विश्वासयन् प्रशंसाभिः इंगितैश्च पुनः पुनः ममैवाभिमुखं स्थित्वा पृच्छत्वं हरिपुङ्गव। प्रयोजनं प्रवेशस्य वनस्यास्य धनुर्धरं शुद्धात्मानौ यदि त्वेतौ जानीहि त्वं प्लवङ्गम
व्याभाषितैर्वा विज्ञेयां स्याद्दुष्टा दुष्टता तयोः इत्येवं कपिराजेन सन्दिष्टो मारुतात्मजः चकार गमने बुद्धिं यत्र तौ रामलक्ष्मणौ तदेदि सम्पूज्य वचस्तु तस्य तत् कपे सुबीतस्य दुरासदस्य च महानुभावो हनुमान् ययौ तथा स यत्र रामोऽति बलश्च लक्ष्मणः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे सुग्रीवमन्त्रो नाम द्वितीयः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।